ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 14వ అధ్యాయం గుణత్రయ విభాగ యోగం 19వ శ్లోకము. నాన్యం గుణేభ్యః కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. ఎప్పుడైతే మనిషి వివేకవంతుడై అన్ని కర్తలు ఈ సత్వ రజస్తమో గుణములే అని తెలుసుకుంటాడో మరియు తనను తాను ఈ గుణముల కంటే వేరగువానిగా తెలుసుకుంటాడో అప్పుడతను నన్ను పొందును. నాణ్యం నాణ్యం గుణేభ్యః గుణేభ్యః కర్తారం కర్తారం నాణ్యం గుణేభ్యః కర్తారం నాణ్యం గుణేభ్యः కర్తారం యదా యదా ద్రష్టానుపశ్యతి ద్రష్టానుపశ్యతి యదా ద్రష్టానుపశ్యతి యదా ద్రష్టానుపశ్యతి. నాణ్యం గుణేభ్యః కర్తారం యదా ద్రష్టానుపశ్యతి నాణ్యం గుణేభ్యः కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ గుణేభ్యశ్చ పరం పరం వేత్తి వేత్తి గుణేభ్యశ్చ పరం వేత్తి గుణేభ్యశ్చ పరం వేత్తి మద్భావం మద్భావం సోధిగచ్చతి సోధిగచ్చతి మద్భావం సోధిగచ్చతి మద్భావం సోధిగచ్చతి. గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. నాణ్యం నాణ్యం గుణేభ్యః గుణేభ్యः కర్తారం కర్తారం నాణ్యం గుణేభ్యః కర్తారం నాణ్యం గుణేభ్యः కర్తారం యదా యదా ద్రష్టానుపశ్యతి ద్రష్టానుపశ్యతి యదా ద్రష్టానుపశ్యతి యదా ద్రష్టానుపశ్యతి. నాణ్యం గుణేభ్యః కర్తారం యదా ద్రష్టానుపశ్యతి నాణ్యం గుణేభ్యः కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ గుణేభ్యశ్చ పరం పరం వేత్తి వేత్తి గుణేభ్యశ్చ పరం వేత్తి గుణేభ్యశ్చ పరం వేత్తి మద్భావం మద్భావం సోధిగచ్చతి సోధిగచ్చతి మద్భావం సోధిగచ్చతి మద్భావం సోధిగచ్చతి. గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. నాణ్యం గుణేభ్యః కర్తారం నాణ్యం గుణేభ్యः కర్తారం యదా ద్రష్టానుపశ్యతి యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి గుణేభ్యశ్చ పరం వేత్తి. मद्भावं सोऽधिगच्छति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। नान्यं गुणेभ्यः कर्तारं। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। सर्व।